ॐ ह्रं ह्रीं ह्रूं ह्रीं ह्रौं सप्ताश्वत्थमारूढं प्रचण्डं काश्यपात्मजम् श्वेतपद्मधरं देवं तं सूर्यं प्रणम्यहम्। अहं भास्करमाश्रयामि मह्यम् सर्वज्ञमादित्यम् अचिन्त्यरूपम् सर्वप्रकाशं जगतां विभासं सर्वानिनाशं प्रणमामि सूर्यम्। सप्तार्चिषं सप्तमुखं सदा वै लोकत्रयं भावयितुं विराजन् तेजस्वरूपं ज्वलनं सुवर्णं तं भास्करं विश्वपते नमामि। त्वं हि सृष्ट्या च पालनाय च नित्यं संसारयन्त्रं परिगृह्य धत्ते कालस्वरूपं विधिशास्त्रवेद्यं लोकत्रये